सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। दशकम् 81। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहम्। पार्थप्रीते पुनरपि मनाक् आस्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविदायागतो भूः। भद्रां भद्रां भवदवरजां कौरवेणार्त्यमानां त्वद्वाचातामहृत कुहनामस्करी शक्रसूनुः। तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः काण्डवप्रीणिताग्निः। भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दाम् अवन्तीं। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात्। भद्रां नाम प्रददुरतदे देवसन्तर्धनाध्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी। पार्थाद्यैरपि अकृतलवणं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरम् अवृताः लक्ष्मणां मद्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुश्चेष्टितानि। स्मृता यातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामाम् उपवनम् इवारातिभवनम्। विबिन्दन् दुर्गाणि त्रुटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुताः शोणितपुरम्। मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् स चक्रे चक्रेण प्रदलितशिरामंक्षु भवता। चतुर्दन्तैः दन्तावलपतिभिरेन्दानसमरं रथाङ्गेन छित्त्वा नरकमकरोस्तीर्णनरकम्। स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजञ्चैकं दत्त्वा प्रचिगयितनागा निजपुरम्। कलेनाबद्धानां स्वगतमनसां 16 पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं। भौमापाकृतकुण्डलं तददितेः दातुं प्रयातो दिवं शक्राद्यैर्महितः समं दयितया द्युस्त्रीषु दत्तक्रिया। हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषयीदृशयिते व्याख्यातुमेवाकृताः। कल्पद्रुमं सत्यभामा भवनभुवि सृजन् ज्येष्ठसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुः लालयन् केलिभेदैः। आश्चर्यात् नारदालोकित विविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।